ओम नमः सूर्याय। इदानीं स्नातकोत्तर पाठ्यक्रमेऽस्मिन् भवतां समेषां स्वागतम् अत्र विद्यते। अयि भो मित्राणि, ज्योतिषगणितस्य अद्यतनीयं यद् पत्रं वर्तते स त्रयोदशपत्रं निर्धारितं वर्तते। पत्रेऽस्मिन् आचार्य कमलाकरेण प्रतिपादित सिद्धांत तत्त्वविवेकः वर्तते। अस्मिन् पत्रे अद्यतनीयः यः पठनीय पाठः वर्तते स वर्तते अष्टमः पाठः। तस्य नाम शृंगोन्नत्युपकरणानि अर्थात शृंगोन्नति साधने कीदृशानि उपकरणानि सन्ति, कानि च तानि, एतादृशं विषयम् अवलम्ब्य चर्चा अस्माभिः क्रियते। प्रत्येकस्यापि पाठस्य कानिचित् उद्देश्यानि भवन्ति। अस्य पाठस्य किं किम् उद्देश्यं वर्तते, कथं च एतस्य अध्ययनम् अस्माभिः करणीयं, यदि विचार्यते चेत् बहूनि उद्देश्यानि अत्र सन्ति। पश्यन्तु, चन्द्रपातस्य ज्ञाने नैपुण्यम् आगमिष्यति, अर्थात् चन्द्रपातस्य ज्ञानं कथं करणीयम्, एतस्मिन् कर्मणि नैपुण्यम् आगमिष्यति। एवमेव बिम्बीय दिग्वृत्त नतान्ध साधने चतुरः भविष्यति यः अयं पाठः पठिष्यति। एवमेव वित्तिभलग्न साधने दक्षः भविष्यति, कथं वित्तिभलग्नस्य संसाधनं कर्तुं शक्यते। एवमेव स्पष्टान्तरांशानयनं नयने तावत् कुशलः भविष्यति। एवमेव शृंगोन्नतेः उपकरणानां ज्ञाने चातुर्यम् आगमिष्यति। शृंगोन्नति प्रतिपादित उपकरणानां ज्ञानं कथं कर्तुं शक्यते, एतस्य ज्ञानेऽपि निपुणो भविष्यति। एवमेव यदि अस्माभिः विचार्यते, प्रत्येकस्मिन् सिद्धान्तग्रन्थे शृंगोन्नत्यधिकारः प्रवर्तितः वर्तते, वर्णितश्च वर्तते। चन्द्रबिम्बे कलायाः ह्रासवृद्धिपूर्वकं शृंगोन्नतिर्विचारः शास्त्रेषु अङ्गीकृतं वर्तते। अमान्ते रविचन्द्रयोः एकसूत्रगतत्वात् विधो चन्द्रस्य ऊर्ध्वखण्डः शुक्लः स्यात्, अधः स्थितः भागः अशुक्लः भवति, सूर्यकिरणसंयोगाभावात् एव भवति। एवमेव यदा शीघ्रगतित्वात् इन्दुप्रदेशो ग्रहाद्यैः अन्तरितः तथा क्रमेण तिर्यग् विकिरणपाताधिक्यात् भूसम्मुखे चन्द्रभागे शुक्लवृद्धिः स्यात्, तत्र दृष्टिस्थानात् कृताभिः बिम्बस्पर्शरेखाभिः स्पष्ट तत्प्रदेशस्य वृत्तत्वस्य वास्तवदृश्यवृत्तत्वमिति। तथा च रविचन्द्रबिम्बद्वय स्पर्शसूची स्पष्ट चन्द्रबिम्बप्रदेशस्यापि वृत्तत्वात् तस्य वास्तवशुक्लत्व संज्ञा शास्त्रेषु प्रतिपादिता वर्तते। वास्तवशुक्लवृत्तप्रदेशः वास्तवात् दृश्य वृत्तांतर्गतः यावन् प्रविष्टः सैव शुक्लभागो दृश्यः। तत्र वास्तव दृश्य शुक्लवृत्त सम्पातौ तु शृंगरूपो भवतः, अर्थात् यथा शृंगस्य दर्शनं पशूनां यत् शृंगदर्शनम् अस्माभिः क्रियते, तादृशम् एव स्वरूपम् एतस्यापि आकाशे भवति चन्द्रमसः। सिद्धान्ततत्त्वविवेक ग्रन्थे प्रतिपादितं वर्तते यत् अमान्ते विधोरूर्ध्वखण्डं सितं स्यात् रवेरेकरास्यं सलिप्ताब्दियोगात् अधः संस्थितं चासितं रश्मियोगात् अथैवं रवेन्दुर्देशो गृहादेः वित्रिभो यथा शुक्लवृद्धिस्तथा स्यात् अहरामुख सम्मुखे त्वं वसितांशुबिम्बे विधुर्गोलकत्वाद् दर्शनाल्प शुक्लं भजेतद् शृंग्याकारमत्र। अत्र शृंगोन्नतेः उपकरणानि तावत् प्रतिपादितानि सन्ति। शृंगोन्नति साधने उपकरणानां प्रयोगः भवति। उपकरण संयोगादेव शृंगोन्नति साधनं कर्तुं शक्यते। कानि च उपकरणानि? प्रथमं तावत् भवति उपकरणम् अर्केन्दुपातः, द्वितीयं भवति त्रिभहीनलग्नम् अर्थात् वित्रिभलग्नम्, तृतीयं यद् भवति दृक्षेपचापम्, एवमेव चतुर्थं यत् कारणं भूतं भवति स वर्तते शशाङ्कवान् अर्थात् चन्द्रशरः। एवमेव बिम्बीय दृग्वृत्तीय नतांशः, अन्तिमः षष्ठ
उपकरणं वर्तते स वर्तते स्पष्टान्तरांशः। अनेन प्रकारेण बहूनि पारिभाषिक पदानि अपि अत्र गृहीतानि सन्ति। पश्यन्तु तावत् एतस्य स्वरूपं कथं वर्तते। अर्धचन्द्राकारे अर्धवृत्ताकारे एतस्य स्वरूपं च चन्द्रबिम्बं वर्तते, तावत् रविबिम्बं वर्तते। ल इति पदं भू इति पदम् अत्र पश्यन्तु, भू च रविचन्द्रकर्णः भवति, भूर रविकर्णो भवति, एवमेव चर बिम्बान्तरसूत्रं भवति, एवमेव च भूर स्पष्टान्तरांशः भवति। यदि वृत्तचित्रस्य निर्दर्शनम् अस्माभिः क्रियते यत् चन्द्रादीनां सर्वेषां ग्रहाणां भ्रमणवृत्तानि विमण्डलानि एव कथ्यन्ते। सूर्यभ्रमणवृत्तं तु क्रान्तिवृत्तमेव भवति। तयोः क्रान्तिविमण्डलयोः यौ सम्पातौ तौ पातसंज्ञकौ भवतः। एवमेव पश्यन्तु चित्रेऽस्मिन् चन्द्रविमण्डलं कीदृशं सन्ति, क्रान्तिविमण्डलं च कीदृशं सन्ति। तत्र एकः सम्पातः प्रथमसम्पातः राहुः भवति, द्वितीयश्च केतुसंज्ञको भवति। एवमेव यदि मूलश्लोकस्य निदर्शनम् अस्माभिः क्रियते चेत् तस्य स्वरूपं भवति अर्केन्दुपातस्त्रिभलहीनलग्नं दृक्षेपचापं च शशाङ्कबाणः बिम्बीय दृग्वृत्तगता नतांसा विधोस्फुटं चान्तरमिन्दुभान्वोः इत्थं विदित्वा प्रथमं ग्रहज्ञैः शृङ्गोन्नतेः सद्गणितं विधेयं बुद्धं न जिष्णुसुतार्जलल्ल पृथुद्दुक श्रीपतिभास्कराद्यैः। एवमेव बहु ग्रंथकाराणाम् अत्र चर्चापि प्रतिपादिता वर्तते। एतस्य व्याख्या प्रसंगे सामान्य रूपेण व्याख्यापि प्रतिपादिता वर्तते। यदि सरलार्थः गृह्यते, पश्यन्तु शृङ्गोन्नतिः उपकरणानि सन्ति सूर्येन्दुपातः वित्रिभलग्नं दृक्षेपः चन्द्रसरः बिम्बीय दृग्वृत्तीय नतांसः सूर्यचन्द्रयोः स्पष्टान्तरांशाश्च। एवं प्रकारेण गणितज्ञैः शृङ्गोन्नति सद्गणितं साधितम्। ब्रह्मगुप्त आर्यभट्ट पृथुदक स्वामी श्रीपति भास्कराद्यैः आचार्यैः शृङ्गोन्नतेः साधनं समीचीनतया न विहितम् एवं प्रतिपादयति कः आचार्य कमलाकरः अस्मिन् विषये। यदि पातस्य परिचयः अस्माभिः उपस्थाप्यते चेत् किं भवति पश्यन्तु। यस्य पारिभाषिक रूपेण अस्माकं शास्त्रे गृहीतं वर्तते यत्र गच्छन्ति चन्द्राद्यास्तद्विमण्डलमुच्यते तत्तु चन्द्रादिखेटानां मीह ऊहनीयं पृथक् पृथक् वेकदम्बाभिधं तस्य पृष्ठकेन्द्रम् उदाहृतं विमण्डले भवृतस्य सम्पातः पात उच्यते। एतादृशी परिभाषा अस्माकं गोल परिभाषायां प्रतिपादिता वर्तते। यत् कथं पातस्यानेनं क्रियते, कः राहुः भवति, कश्च तावत् केतुः भवति। अनेन प्रकारेण तावत् स्वरूपमपि एवं प्रत्यक्षतया भवतां पुरस्तात् दृश्यते। क्रान्तिविमण्डलम् इदं वर्तते, इदं च चन्द्रविमण्डलम्। अनयोः सम्पातः प्रथमस्तात् राहुः, द्वितीयश्च केतुः संज्ञको भवति। अर्वाचीन ज्योतिर्विज्ञानेपि बहुसम्मतम् अर्वाचीन विचारसम्मतं मतमपि प्रतिपादितं वर्तते। तावत् चन्द्रविमण्डल रविमण्डलयोः पूर्व सम्पात बिन्दु राहु, पश्चिम सम्पात बिन्दुश्च केतुः प्रतिपादितं वर्तते। चन्द्रविमण्डलस्य क्रान्तवृत्तात् कोणीयं नमनं तावत् 5 अंश परिमितम् आसन्नतया प्रतिपादितं वर्तते। चन्द्रः उत्तरस्यां गच्छन् यत्र क्रान्तिवृत्तम् उल्लङ्घयति तत् सम्पातस्थानं तावत् राहुसंज्ञकम्। एवं च दक्षिणं गच्छन् यत्रोल्लङ्घयति तत् सम्पातस्थानं केतुसंज्ञं च प्रतिपादितं वर्तते। एवमेव तावत् चन्द्रग्रहणावसरे चन्द्रः भूभां प्रविशति तदा भवति ग्रहणं। भूभा सदैव क्रान्तिवृत्ते भ्रमति। भूभायाश्चन्द्रेण सह योगः क्रान्तवृत्तचन्द्रविमण्डलयोः सम्पातरूपयोः राहुकेतुसंज्ञकयोः मुखत्वेन तत्र स्थानयोः एव कारणत्वेन स्वीकृतं वर्तते। यथा पुराणेषु राहुकेतो इत्यादीनां चर्चा प्रतिपादिता वर्तते। एवमेव ग्रहपात भग्नः अपि प्रतिपादिताः सन्ति। रविः यस्मिन् वृत्ते भ्रमति तस्मिन् वृत्ते अन्ये ग्रहाः न भ्रमणं कुर्वन्ति। रवेः भ्रमणं क्रान्तिवृत्ते भवति। अन्ये ये ग्रहाः सन्ति ते सर्वे स्वस्व सरतुल्य अंतरे स्वस्व विमण्डले भ्रमन्ति।
क्रांतिवृत्तस्य विमण्डलस्य च सम्पातः अर्थसंज्ञको उच्यते। तत्रैव पूर्व सम्पातो राहु पश्चिम सम्पातश्च केतु संज्ञको भवति। एवमेव तावत् एतेषां गतिविशेषेण विक्षेपाणां चर्चा अपि तावत् प्रतिपादिता वर्तते। यदि च अस्माभिः एतस्य आनयनं क्रियते चेत् मूलश्लोकम् अस्माभिः उपस्थाप्यते। पश्यन्तु, मनुदस्रास्तु कौजस्य बौद्धस्याष्टसागरः कृताद्रिचन्द्राजैवस्य त्रिखाङ्काङ्कश्च तथा भृगुः शनिपातस्य भगणः कल्पे जमरसर्तवः भगणः पूर्वमेवात्र प्रोक्ताश्चन्द्रो च पातयोः। एवमेव प्रतिपादितम्। सिद्धांत शिरोमणि सूर्य सिद्धांत मतेन ग्रहाणां पातः तावत् एतस्य यदि चर्चा क्रियते तर्हि पश्यन्तु, भास्कर मतेन तावत् ग्रहाणां पातः कीदृशः वर्णितः वर्तते। पश्यन्तु, तावत् आलेख मध्ये चंद्रपातः कथं वर्तते, कुजपातः, बुधपातः, गुरुपातः, शुक्रपातः, शनिपातः एवं एतादृशानां तावत् भास्कर मतेन अन्यच्च सूर्य सिद्धांत मतेन उभयोः अत्र चर्चा परिकृता वर्तते। एवमेव यदि अनुपातः अस्माभिः क्रियते, अनुपातीय गणना च क्रियते, तत्र किं भवति, तत्र उक्तमस्ति यत् कल्पकुदिनैः ग्रहाणां कल्पीय भगणः तदा जुगकुदिनैः किमिति। यथा पश्यन्तु, पातभगणः कल्पकुदानि कल्पकुदिनैः कल्पपातभगणः तदा आहर्गणैः किम्। एवमेव कल्पकुदिनैः यदि कल्पपातभगणः तदा एकस्मिन् दिने किमिति पातगति अर्थात राहुर्गति आगच्छति। यथा तत्र 10 तावत् 3-10 परिमितं परिकल्पितं वर्तते। तावत् अत्र यदि वित्रिभुलग्नं दृक्क्षेपस्य चर्चा क्रियते, यदि इदमपि उपकरणभूतं वर्तते, कस्य, शृङ्गोन्नतेः साधनस्य, तत्र किं भवति, अभीष्ट काले क्रांति वृत्तस्य यः प्रदेशः प्राक् क्षितिजे लगते तदेव रास्यादिकं लग्नम् अस्माकं शास्त्रे प्रतिपादितं वर्तते। ततो अर्थात लग्न बिन्दुः 90 वृत्तं दृक्क्षेप मंडलम् उच्यते। दृक्क्षेप मंडलम तावत् क्रांति वृत्ते क्षितिजोर्ध्वे यत्र लगति तत् वित्रिभुलग्नं कथ्यते। वित्रिभुलग्नस्य नतांशज्या दृक्क्षेपः वित्रिभस्य उन्नतांशज्या दृग्गति तावत् प्रतिपादिता वर्तते। यथा पश्यन्तु, तावत् गोल परिभाषायां लग्न बिंदुर 90 वृत्तं दृक्क्षेप मंडलम तद्भववृत्ते द्युतं यत्र कुजोर्ध्वं वित्रिभं हि तत् वित्रिभस्य नतांशज्या दृक्क्षेपः कथ्यते बुधैः तथा तस्य उन्नतांशज्या यासा दृग्गतिरुच्यते। एतादृशी एव परिभाषा प्रतिपादिता वर्तते। यथा पश्यन्तु, अस्मिन् गोले कीदृशं स्वरूपं वर्तते। क्षितिजवृत्तं किं भवति, क्रान्तिवृत्तं किम्, अनयोः वशादेव तत्र लग्नाग्रा निष्पद्यते। एवमेव वित्रिभस्य नतांशाः, मध्यनतांशाः, जाम्योत्तरवृत्तं, लग्नाग्रा, दृक्क्षेपवृत्तं, अन्य एतादृशानां वृत्तानां परिगणना अपि यत्र प्रतिपादिता वर्तते। यथा पश्यन्तु, ल लग्नं, पु पूर्वषष्टिकं, लपु अग्राचापम्, एवमेव लग्नात् पूर्वषष्टिकावधि क्षितिज वृत्ते दृश क्षितिजे जाम्योत्तर वृत्तांतर चापतुल्यं, म मध्यलग्नं, ख म मध्यनतांशः, एवमेव मी वी म तावत् फलचापम्। अनेन प्रकारेण तावत् एतादृशानां विषयाणाम् अनुपातोऽपि प्रतिपादितं वर्तते। यत् यदि त्रिज्यायां सम्मुखे मध्यनतांशज्या प्राप्यते तदा लग्नाग्रया किमिति कोणानुपातेन वित्रिभ तावत् मध्यलग्नान्तरज्या फलं निष्पद्यते। अनेन प्रकारेण सूर्य सिद्धान्तेऽपि प्रतिपादितं वर्तते यत् मध्योदयज्याभ्यस्ता त्रिज्याप्ता वर्गितं फलं मध्यज्यावर्ग विश्लिष्टं दृक्क्षेपः शीर्षतः पदं तत्त्रिज्यावर्ग विश्लेषान् मूलं संकोच दृग्गतिः नतांश बाहुकोटिजे स्फुटे दृक्क्षेप दृग्गते। एवं अत्र तावत् अनुपातः अस्माभिः दृश्यते। भागफलं पश्यन्तु, त्रिज्यायां मध्यज्या तदि लग्नाग्रज्या किमिति, एवं वर्गान्तर पदम् अंतरं क्रियते, मध्यम दृक्क्षेपः भवति।
अनेन प्रकारेण शंकु साधनम अपि प्रतिपादितं वर्तते अस्मिन् श्लोके। एतादृशानां बहूनां विषयाणां साधनम् अत्र प्रतिपादितं वर्तते। अन्यं यद् उपकरणं वर्तते तद् वर्तते सरः। बाणस्य परिचर्चा क्रियते। सर परिचयः यदि अस्माभिः क्रियते चेत् किं भवति? ग्रहादि बिंबो परिगत कदम्ब प्रोत वृत्तम क्रांति वृत्ते यत्र लगति स्पृशति तद ग्रहादीनां स्थानम् इति प्रतिपादितं वर्तते। बिंबात् स्थानावधि कदम्ब प्रोत वृत्ते मध्यमो सरो भवति। स्थानीय बिंबीय होरात्र वृत्तयोरन्तरं ध्रुव प्रोते स्फुटः सरः प्रतिपादितः वर्तते। यथा पश्यन्तु अस्मिन् आलेखे तत्र चंद्रविमण्डलं क्रांतिविमण्डलं तत्र किं किं भवति? च एक चंद्रविमण्डले च इति स्थानं, क्रांतिवृत्ते स्था इति स्थानम्। अत्र किं? क पदेन कदम्ब स्थानं, पा पदेन पातः, पा च पा इत्यस्मिन् पदेन तावत् चंद्रविमण्डलस्य ज्ञानं भवति। पा स्था स पा इत्यनेन क्रांतिवृत्तं, च पदेन चंद्रबिम्बं, च स्था पदेन तावत् इष्टसरः कदम्ब प्रोतवृत्ते गृह्यते। अनेन प्रकारेण चापजात त्रिभुजयोः साजात्यात् अत्र अनुपातोऽपि क्रियते। यथा एतस्य स्वरूपं भवतां पुरस्तात् दृश्यते। पश्यन्तु तावत् पापमित तावत् अन्तरायां पौष मिलति तदा पाच मध्ये किमिति। एवं तस्य अन्तर्वशात् च स्थार्थात् इष्टसरज्ञा प्राप्यते। अनेन प्रकारेण अनुपातोऽपि प्रतिपादितं वर्तते। यदि एतस्य विषये अन्विष्यते चेत् किं भवति? सपाद तत्कालिक चंद्र दुर्जा हवैर्हिता व्यासदलेन भक्ता सपात शीत द्युति गोल दिक्स्यात् विक्षेपः इंदो सच बाण संज्ञा। वस्तुतः चंद्रो विमंडले भ्रमति, क्रांति मंडलस्य विमंडलस्य च सपातः भवति, सपात संज्ञको भवति। सपातो मेनान्तात् विलोमं गच्छति, तस्मात् पाताग्रतः त्रिभिः अंतरे तद्विमण्डलं सार्धैः चतुर्भिः भागैः क्रांतिवृत्ताद् उत्तरितो भवति। पातात् पृष्ठतः त्रिभिः अंतरे तैरेव भागैः दक्षिणतो भवति। अथ विमण्डलगतस्य चन्द्रस्य क्रान्तिविमण्डलेन सह यदन्तरं स जाम्योत्तरो विक्षेपः तथा प्रतिपादितं वर्तते। सूर्यसिद्धान्ते पश्यन्तु। भचक्रलिप्तसित्यंशं परमं दक्षिणोत्तरं विक्षिप्यते सपातेन स्वक्रान्त्यन्तादनुष्णगुः तन्नमांसं द्विगुणितं जीवस्त्रिगुणितं कुजः बुध शुक्रार्कजः पातैर्विक्षिप्यन्ते चतुर्गुणा। पश्यन्तु चक्रेऽस्मिन् विक्षेपकलः प्रतिपादिता वर्तते। चन्द्रस्य, भौमस्य, बुधस्य, गुरोः, शुक्रस्य, शनेश्च। अन्य यद् वैशिष्ट्यं वर्तते बिंबीय दृग्वृत्तीय नतांश साधनम्। खमध्याद् ग्रहगतं वृत्तं दृग्वृत्तं कथ्यते। दृग्वृत्ते खमध्याद् ग्रह पर्यन्तं नतांशाः भवन्ति। नतांश चापस्य ज्या दृग्ज्या कथ्यते। वस्तुतः दृग्वृत्ते ग्रहात् क्षितिज वृत्त पर्यन्तम् उन्नतांशाः भवन्ति। उन्नतांशस्य ज्या शंकुः उच्यते। दृग्वृत्तात् पूर्वापर वृत्त पर्यन्तं क्षितिज वृत्ते दिगंशाः भवन्ति। तथा च दिगंश चापस्य ज्या सा दिग्ज्या इति उच्यते। यथा गोल परिभाषायां प्रतिपादितं वर्तते। ग्रहस्थानादि संलग्नं वृत्तं यच्च खमध्यगं दृग्वृत्तं कथ्यते। तत्र ग्रहस्थानादिकावधि क्षितिजाद् उन्नतांशासु खमध्या च नतांशकाः उन्नतांशजका शंकु नतांशज्यात् दृग्जका। दृग्वृत्त समवृत्तान्तः क्षितिजे च दिगंशकाः तज्ज्या दिग्ज्या समाख्याता गोल विद्यादिचक्षणैः। एवं एतस्य स्वरूपं भवतां पुरस्तात् दृश्यते। गोल माध्यमेन पश्यन्तु। दृग्ज्या किं भवति? शंकु कथम् उत्पद्यते? क्षितिजे तत्र धारातलं के इति पदेन केन्द्रं कथं च प्रतिपादितं वर्तते। एतस्य परिचयोऽपि दृश्यते। ख पदेन खमध्यं, ग्र पदेन ग्रहबिम्बं, ख ग्र ग अ क इति पदेन दृग्वृत्तम्, एवमेव क के ग इति पदेन क्षितिज धारातलं प्रतिपादितं वर्तते। खग्र पदेन नतांशाः उन्नतांशाः उन्नतांशज्या दृग्ज्या नतांश उन्नतांशजका शंकु अनतांशज्या तद्दृग्जका। एवं पल्भावसात् साधिताः नतांशाः पृष्ठीयाः भवन्ति।
छायाक्षेत्रस्य पृष्ठ क्षितिज एव समुत्पत्तित्वात् क्षेत्रैः तत्रैव साजात दर्शनाच्च तावत् पृष्ठीय नतांशेषु लंबन संस्कारेण गर्भीयो नतांशो भवितुं शक्यते। एवमत्र पश्यन्तु तावत् कथं खस्सस्तिकात् सूर्य केन्द्रावधि दृङ् मंडल रूप जाम्योत्तर वर्तीय चापस्य ज्या नतांश ज्या तत्तुल्यः भुजः महाशंको कोटिः त्रिज्या कर्णः इति अक्षक्षेत्रम् अप्यत्र निष्पद्यते। अनयोः साजात्यात् अनुपातः यदि क्रियते चेत् किं भवति? यदि छायाकर्णतुल्यकर्णे छायाभुजः तदा त्रिज्यातुल्यकर्णे क इति। एवमत्र निष्पद्यते तावत् खस्सस्तिकात् सूर्यपर्यन्तं जाम्योत्तरवृत्तीय चापं भवति। यथा प्रतिपादितं वर्तते मध्य छाया भुजस्तेना गुणिता त्रिभुमौर्विका स्वकर्णाप्ता धनुर्लिप्ता नतस्ता दक्षिणी भुजे उत्तराश्चोत्तरे जाम्यः सूर्यक्रांति विलिप्तः। अत्र क्षेत्र प्रदर्शनं क्रियते मया क्रांति विमण्डलं चंद्र विमण्डलं तत्र राहु केतु इत्येषां दर्शनम् अपि क्रियते। एवमेव एतस्य स्वरूपं चंद्र विमण्डलस्य क्रांति विमण्डलस्य भवतां पुरस्तात् मया उपस्थापितं वर्तते। पश्यन्तु कीदृशमस्य स्वरूपं भवति। अन्ये यदि विचारः क्रियते दृक्षेप वृत्तं कथं भवति, याम्योत्तर वृत्तं कथं भवति, पूर्वापरं यदन्तरं वर्तते पूर्वापरस्य ज्ञानं यदा क्रियते तत्तु कथं भवति। यथा अस्मिन् तावत् आलेखे वर्तते लिखितं वर्तते क ख ग घ दृक्षेप वृत्तं ख खमध्यम एवमेव बि वित्रिभम बि तावत् ख मध्येन खमध्यम बि पदेन वित्रिभलग्नं ख वि पदेन वित्रिभलग्नस्य नतांशः ज्या ख वि मतेन तावत् दृक्षेपः। एवमेव एतादृशाः बहवः विषयाः अपि अत्र अध्येतव्याः सन्ति, पठनीयाश्च वर्तन्ते, येषां माध्यमेन तावत् शृङ्गो नृत्योपकरणानां ज्ञानं कर्तुं शक्यते। न केवलम् एकमेव तावत् उपकरणभूतम् अत्र वर्तते, अपितु तावत् चन्द्रस्य स्वरूपज्ञानं तावत् शृङ्गोन्नति ज्ञानम् अतीव महत्वपूर्णं वर्तते। न केवलं सिद्धान्तशास्त्रे अपितु फलितेपि। फलितशास्त्रे विशेषरूपेण तावत् मुहूर्तशास्त्रे एतस्य बृहत् परिकल्पना वर्तते। संहर्ग महर्गयोः ज्ञानं शृङ्गोन्नति माध्यमेनैव कर्तुं शक्यते। अतस्मादेव कारणात् आचार्येण तावत् उपकरणानां चर्चा प्राथम्येन कृतम् इति। शृङ्गोन्नति साधनं शुक्लव्रतत्व साधनादीनाम् एतादृशानां बहूनां विषयाणां चर्चा सिद्धान्तग्रन्थे प्रतिपादिता वर्तते। परं च यदि अस्माभिः विचार्यते चेत् कथं शृङ्गोन्नति उपकरणं भवति, कीदृशानि च तानि उपकरणानि सन्ति, कथम् एतस्य ज्ञानम् अस्माभिः करणीयं, तत्तु प्रायः सर्वेष्वपि सिद्धान्तग्रन्थेषु एतस्या परिचर्चा वर्तते। यदि अस्माभिः सामासरूपेण सारांशिकारूपेण च एतस्य ज्ञानं क्रियते यत् पाठेऽस्मिन् कीदृशं वैशिष्ट्यं वर्तते, कथं च अस्माभिः एतस्य अध्ययनं करणीयं चेत् किं भवति? शृङ्गोन्नतेः उपकरणानि शृङ्गोन्नति उपकरणानि इति कथ्यन्ते। अर्थात् शृङ्गोन्नतेः साधने यानि उपकरणानि प्रयुज्यन्ते तान्येव शृङ्गोन्नत्युपकरणानि इति। अर्थात् यं विहाय एतस्य संसाधनम् अस्माभिः न कर्तुं शक्यते तानि एव उपकरणानि सन्ति, येषां साहाय्यं सम्प्राप्य शृङ्गोन्नति प्रभृतिदृश्यपदार्थस्य संसाधनम् अस्माभिः कर्तुं शक्यते। अर्केन्दुपातः त्रिभहीनलग्नं दृक्षेपचापं चन्द्रसरः बिम्बीय दिग्वृत्तीयनतांसः अस्पष्टान्तरांसः इमे शृङ्गोन्नते उपकरणानि सन्ति यथा ग्रन्थेषु प्रतिपादितानि सन्ति। तत्र चन्द्रादीनां सर्वेषां ग्रहाणां भ्रमणवृत्तानि विमण्डलानि कथ्यन्ते। सूर्यभ्रमणवृत्तं च क्रान्तिवृत्तं तयोः क्रान्तिविमण्डलयोः जौ सम्पातौ तौ पातसंज्ञकौ भवतः। तत्र चन्द्रस्य जौ पातौ तौ राहुकेतुसंज्ञकौ स्तः। अपरं लग्नस्थानात् नवत्यंश चापवृत्त व्यासार्धेन निर्मितं व्रतं दृक्षेपवृत्तं भवति। तत्र दृक्षेपवृत्ते
क्रांत वृत्ते क्षितिजोर्ध्वे च जत्र लगति तत्र भवति वित्रिभलग्नम कुजोर्ध्वम वित्रिभम हि तत् वित्रिभस्य नतांश जहाँ तावत दृक्षेपः कथ्यते एवं च वित्रिभस्य उन्नतांशः तावत् किं भवति ज्यारूपेण दृग्गति उच्यते। एतस्मादेव कारणात् ग्रहबिम्बगत कदम्ब प्रोत वृत्तं क्रांति वृत्ते यत्र लगति तत् ग्रहस्थानं भवति तत्रैव स्थान बिंबयोः यदन्तरं कदम्ब प्रोत वृत्ते तावस्तस्य विक्षेप इति संज्ञा। तत्र किं भवति वैशिष्ट्यं त्रिज्या तुल्यांतरे सरस्य परमत्वं भवति पातस्थाने सरस्याभावः प्रत्यक्षतया अस्माभिः परिदृश्यते। वस्तुतः खमध्यगतं ग्रहगतं च वृत्तं त्रिवृत्तम् उच्यते। खमध्यात् ग्रहावधि दृग्वृत्ते नतांसाः भवन्ति। या नतांसानां ज्या भवति सा च दृग्ज्या उच्यते। एवमेव ग्रहात् क्षितिजावधि उन्नतांसानां ज्या शंकुः प्रतिपादिता वर्तते। अतो अत्र जानि उपकरणानि प्रतिपादितानि सन्ति तासां साहाय्यं संप्राप्य अर्थात् तेषां समेषामपि उपकरणानां साहाय्यं प्राप्य शृङ्गोन्नतिः संसाधनं कर्तुं शक्यते। चन्द्रस्य शृङ्गोन्नति संसाधनम् अतीव महत्वपूर्णं तथ्यं वर्तते, गणितीयं च वर्तते। एतस्य वैज्ञानिकम् अध्ययनम् अपि अस्माभिः कर्तुं शक्यते। शृङ्गोन्नतिम् अवलम्ब्य एव अस्माकं पूर्वाचार्याः बहुविध फलस्य परिकल्पना च कृता वर्तते। तद्वशात् बहूनां विषयाणां परिचर्चा बहूनां विषयाणाम् अध्ययनं च सरलतया प्रतिपादिता वर्तते। अस्माभिः एतस्य अध्ययनम् अपि अवश्यमेव करणीयं। परञ्च शृङ्गोन्नति साधनभूत पदार्थस्य ज्ञानं तदैव अस्माभिः कर्तुं शक्यते यदा उपकरणस्य महत्वपूर्णं ज्ञानं भवेत्। अतः अत्रैव उक्त्वा अहं विरमामि। जयतु भारतम्, जयतु संस्कृतम्।